देव्याहते तत्र महासुरेन्द्रे सेन्द्रासुरावह्नि पुरोगमास्ताम् कात्यायनीम् तुष्टुपुरिष्टराभाद्विकासि वक्त्राब्जविकासिताशाः देवि प्रपन्नार्तिहरे प्रसीद प्रसीद मातर्जगतोऽखिलस्य प्रसीद विश्वेश्वरि पाहि विश्वम् त्वमीश्वरी देवि चराचरस्य आधारभूता जगतस्त्वमेका महीः स्वरूपेण यतस्थितासि अपाम् स्वरूपस्थितया त्वयैतदाप्यायते कृत्स्नमलङ्घ्य वीर्ये त्वम् वैष्णवी शक्तिरनन्तवीर्या विश्वस्य बीजम् परमासि माया सम्मोहितम् देवि समस्तमेतत्त्वम् वै प्रसन्ना भुवि मुक्तिहेतुः विद्याः समस्तास्तव देवि भेदाः स्त्रियः समस्ताः सकला जगत्सु त्वयैकया पूरितमम्बयैतत्काते स्तुतिस्तव्यपरापरोक्तिः सर्वभूता यदा देवी भुक्तिमुक्तिप्रदायिनी त्वम् स्तुता स्तुत एका वा भवन्ति परमोक्तयः सर्वस्य बुद्धिरूपेण जनस्य हृदि संस्थिते स्वर्गापवर्गदे देवि नारायणि नमोऽस्तु ते कलाकाष्ठादिरूपेण परिणामप्रदायिनी